सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। पञ्चमः श्लोकः। तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरांसार्पितचारुबाहुरानन्दयन्स्तानभिराममूर्त्या। पदच्छेदः। तत् एतत् आज्ञाय भवान् अवाप्तः सः एव लक्ष्म्या बहिः अम्बुजाक्ष खगेश्वरांसार्पितचारुबाहुः आनन्दयन् तान् अभिराममूर्त्या। अन्वयः। हे अम्बुजाक्ष, भवान् तत् एतत् आज्ञाय लक्ष्म्या सह एव खगेश्वरांसार्पितचारुबाहुः अभिराममूर्त्या तान् आनन्दयन् बहिः अवाप्तः। हे अम्बुजाक्ष, अम्बुजे इव अक्षिणी यस्य सः तथाविध। हे पुण्डरीकाक्ष, अनेन सम्बोधनेन भगवतः प्रसन्नभावं द्योतयति। हे अम्बुजाक्ष, भवान् तत् एतत् आज्ञाय, भवान् भगवान् विष्णुः, तत् तदा इति पाठभेदः तस्मिन्नवसरे। तत् एतत् आज्ञाय स्वकीयानां सज्जनातिक्रमणं सज्जनप्रतिरोधम् आज्ञाय ज्ञात्वा विबुध्य सनकादीनां वैकुण्ठप्राप्तिं जयविजययोः तत्प्रतिकूलाचरणं मुनीनां कोपं शापवृत्तान्तं च सर्वम् आज्ञाय ज्ञात्वा लक्ष्म्या सह एव श्रीभगवत्या साकमेव खगेश्वरांसार्पितचारुबाहुः, खगेश्वरः गरुडः, अंसः स्कन्धप्रदेशः, खगेश्वरस्य अंसयोः अर्पितौ विन्यस्तौ चारुबाहु यस्य सः, पक्षीन्द्रस्य गरुडस्य स्कन्धदेशे न्यस्तमनोहरभुजः, आजानुलम्बी पीवरः भुजः अस्य, श्रीगरुडस्य वामांसदेशदत्तकराम्बुजः, भगवान् अभिराममूर्त्या, अभिरामया, अतिमनोहरया मूर्त्या, अतिमनोहरेण शरीरेण सुन्दरविग्रहेण अभिराममूर्त्या उपलक्षितः त्वं भगवान् तान् सनकादीन् आनन्दयन् सन्तोषयन् आनन्दं जनयन् ब्रह्मानन्दपरितृप्तानामपि शरीरमनःक्षोभं जनयन् इत्यर्थः। आनन्दयन् बहिः अवाप्तः, मणिभवनस्य बाह्याङ्गणे अवाप्तः प्राप्तः निष्क्रान्तः, लक्ष्म्या सह गरुडारूढः सन् प्राप्तः। दिदृक्षूणां पुरतः प्रत्यक्षः भवति भगवान् इति भगवतः भक्तवात्सल्यं सूचयति। भागवते तृतीये स्कन्धे 15 अध्याये एवं तदैव भगवान् अरविन्दनाभः स्वानां विबुध्य सततिक्रममार्यहृद्यः तस्मिन्ययौ परमहंसमहामुनीनामन्वेषणीयचरणौ चलयन् सह श्रीः। आर्यहृद्यः अरविन्दनाभः पद्मनाभः भगवान् स्वानाम् एवं सततिक्रमम् अतिक्रमं तदा एव विबुध्य सह श्रीः श्रीदेवी सहितः सन् परमहंसमहामुनीनाम् अन्वेषणीयचरणौ चलयन् तस्मिन् ययौ तत्र प्राप्तवान्। तत्र पीतांशुके पृथुनितम्बिनि विस्फुरन्त्या काञ्च्यालिभिर्विरुतया वनमालया च वल्गुप्रकोष्ठवलयं विनतासुतांसे विन्यस्तहस्तमितरेण धुनानमब्जम्। पृथुनितम्बिनि पीतांशुके विस्फुरन्त्या काञ्च्या अलिभिः विरुतया वनमालया च विनतासुतांसे गरुडस्य अंसे वल्गुप्रकोष्ठवलयं विन्यस्तहस्तम् इतरेण अब्जं पद्मं धुनानं
भगवन्तं सनकादयः दृष्टवन्तः। तथाविधं भगवन्तं निरीक्ष्य मुदा सनकादयः नेमुः। भगवान् विष्णुश्च तदा भगवद्वास्तकर्तृक सज्जनातिक्रमं ज्ञात्वा श्रीलक्ष्मीदेव्या साकं गरुडाधिरूढः सन् सनकादीन् सन्तोषयन् वैकुण्ठे सप्तमकक्षायाः बाह्याङ्गणे प्रापत् इति सारः। तदेतदाज्ञाय भवान् अवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरांसार्पितचारुबाहुरानन्दयन्स्तानभिराममूर्त्या। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।